नमस्ते प्रियप्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 37तमः श्लोकः अहमत्र पठामि। हदो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अतः श्लोकस्य पदच्छेदः हदः वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अनन्तरं श्लोकस्य अस्य अन्वयः हे कौन्तेय हदो वा स्वर्गं प्राप्स्यसि जित्वा वा महीं भोक्ष्यसे तस्माद् युद्धाय कृतनिश्चयः उत्तिष्ठ। अतः श्लोकस्य सारांशः भो अर्जुन यदि भवान् धर्मयुद्धं चरेत् तर्हि मङ्गलमेव भवेत्। यदि म्रियते तर्हि वीरस्वर्गं जयति तर्हि राज्याधिपत्यं च लभेत। अतः युद्धाय कृतनिश्चयः भूत्वा उत्तिष्ठ युद्धसन्नद्धो भव। इत्येव श्लोकस्य सारांशः। धन्यवादः।